और जो अगले हमारे वक्ता हैं आप सब जानते हैं, प्रोफेसर रमेश कुमार पांडे जी, जो भी नवोदित विश्वविद्यालय, केंद्रीय विश्वविद्यालय श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय के वाइस चांसलर हैं। इससे पहले भी वहाँ के वो वाइस चांसलर थे, जो वो विद्यापीठ डीम्ड यूनिवर्सिटी थी। और ये साहित्य के बहुत बड़े विद्वान हैं और आप देखेंगे कि इनकी शिक्षा दीक्षा पूरी BHU से हुई है और साथ में आचार्य की डिग्री संपूर्ण संस्कृत विश्वविद्यालय से हुई है और डीलिट इनकी कामेश्वर सिंह संस्कृत विश्वविद्यालय दरभंगा से भी है। और साहित्य के साथ साथ इनकी रुचि और इनकी विशेषज्ञता मैनुस्क्रिप्टोलॉजी में भी है। तो ये मुझे लग रहा है कि बड़ी ये अप्रोप्रिएट है उनका यहाँ पर होना कि हम लोग पांडुलिपि के विशाल भंडार जो भारत में मौजूद हैं और कई देशों में मौजूद हैं, इनको कैसे हम एक प्लेटफॉर्म पे डिजिटाइज करके ला सकें और कैसे सबके सामने प्रस्तुत कर सकें। तो उनका मार्गदर्शन, उनकी एक्सपर्टीज़ हमारे लिए बहुत ही सहायक होगी। और देखिए आपकी उनकी जो विदेश असाइनमेंट्स हैं वो कई देशों में, अमेरिका में हम लोग साथ ही गए थे, सेमिनार में साथ ही थे, इटली में भी गए हैं, मंगोलिया में, जापान में, वेस्ट इंडीज, ट्रिनिडाद टोबैगो में, जर्मनी, फ्रांस और कोरिया। काफ़ी इनका एक विस्तार रहा है, इनके एकेडमिक सहयोग का विस्तार बहुत बड़ा रहा है। और प्रशासनिक जो इनकी ड्यूटी रही हैं वो क्रिएटिव डिपार्टमेंट रहे हैं, विजिलेंस ऑफिसर रहे हैं, NAAC कोऑर्डिनेटर रहे हैं, बोर्ड ऑफ स्टडीज़ के मेंबर हैं कई संस्थाओं के, और ये कुलपति तो विद्यापीठ के हैं ही। अब बहुत ही सहृदय और मित्रवत हैं इनका व्यवहार, और जब भी हम इनसे आग्रह करते हैं ये ना बिल्कुल नहीं करते। और कभी भी 1 दिन 2 दिन के ही अंतराल में इनको हम कहते हैं कि हमारे यहाँ आ जाइए, तो बिल्कुल ये इनका प्रेम हमारे लिए है कि कभी इन्होंने ना नहीं कहा। और हम उनका अभिनंदन करते हैं और उनसे आग्रह करते हैं कि अपना वो वैलिडिक्टरी स्पीच हमारे सामने रखें। बहुत बहुत धन्यवाद। प्रोफेसर पांडे जी। हाँ, ओके। कहीं आएगा इससे? हो गया जी। श्रूयते इदानीं? आरूढ़ा श्वेतहंसे निवसतु हृदये दक्षिणे चाक्षसूत्रं वामे हस्ते दधाना कनकपटकृतं पुस्तकं ज्ञानगम्या सा वीणां वादयन्ती स्वमुकुलकरकैः शास्त्रविज्ञानशब्दैः क्रीडन्ती दिव्यरूपा करकमलधरा भारती सुप्रसन्ना, भारती सुप्रसन्ना। परमादरणीयाः अध्यक्षाः अथ च सम्प्राप्ताः अस्माकं बीजभाषणकर्तारः डॉक्टर पद्मश्री चमुकृष्ण शास्त्री महोदयाः, मुख्यातिथ्याः कविकुलगुरु कालिदास विश्वविद्यालयस्य कुलपतयः आचार्याः प्रोफेसर वर्खेड़ी महोदयाः, अस्माकं संयोजकाः सुहृदः प्रोफेसर गिरीशनाथ झा महाभागाः, अन्ये प्रतिभागिनः छात्राः, आचार्याः। वस्तुतः एतद् मत् सौभाग्यं यत् अस्मिन् कार्यक्रमे अहम् अत्र उपस्थितोऽस्मि। आचार्य गिरीशनाथ झा महोदयः यदा प्रभृति संपर्कः जातः तदा प्रभृत्येव अस्माकमपि प्रवृत्तिः शनैः शनैः तन्त्रज्ञाने भवति स्म। यतोहि ते संगणकीय भाषाम् अधिकृत्य भाषणं तत्रापि बहु आयोजयन्ति। अत्रापि अस्माकं विद्यापीठे यदा ते अस्माकम् आन्तरिक गुणवत्ता प्रकोष्ठस्य सदस्याः आसन्, अस्माकं विविधासु कार्यशालासु च आगत्य अस्माकं शोधच्छात्रान् प्रबोधितवन्तः कथं तावत् तन्त्रज्ञानेन संस्कृताध्ययने साहाय्यं लभ्यते, कथं तावत् पुस्तकालयानां प्रयोगं कर्तुं शक्नुवन्ति अस्माकं छात्राः। एतत् सर्वं ते अत्रापि आगत्य अस्माकं छात्रान् अध्यापकान् च प्रबोधितवन्तः। एतद् यत् कार्यम् इदानीं प्रचलति अत्यन्तम् उपयोगी वर्तते। वस्तुतः अस्मिन् दुर्दान्तकाले
अहं पश्यामि अस्माकं संस्कृतस्य छात्राः अध्यापकाः संस्कृतस्य नेतारः चमुकृष्णशास्त्री प्रभृतयः अत्यन्तं जागरूकाः सन्ति। तर्हि वैदिकं यद् वचनं वर्तते वयं राष्ट्रे जागृयाम पुरोहिताः, तो संस्कृतज्ञाः यदापि संस्कृतौ अथवा देशे किमपि आक्रमणं भवति तदा ते सर्वतोभावेन जागरूकाः भवन्ति। ते एव विचार्यन्ते किं करणीयं किम् अकरणीयं, कथं वा कर्तव्यं कथं वा अकर्तव्यम्, एतत् सर्वं तावत् अस्माकं संस्कृतज्ञैः सर्वदा क्रियते। प्रत्येकं समये एतत् कृतम् अस्ति। वस्तुतः अस्मिन् समये यत् कार्यं क्रियते तस्य सूत्रम् अहं नाट्यशास्त्रे पश्यामि। मुनिना भरतेन यन् नाट्यशास्त्रं लिखितं तत्र तेन लिखितम् अस्ति, यदा सर्वे देवाः इन्द्रादिदेवाः ब्राह्मणः समक्षं गताः तदानीं तैः उक्तम्, इदानीं यो हि वेदः वर्तते तस्य अभ्यासः न दृश्यते, अतएव सर्वेषां ज्ञानम् अपि न भवति, यतोहि ज्ञानस्य मुख्यं स्रोतः वेद एव वर्तते, वेदाध्ययनमेव न भवति। तर्हि सर्वे ज्ञानविमुखाः भवन्ति, अतएव किं कर्तव्यं किम् अकर्तव्यं ते न जानन्ति। तर्हि कर्तव्यज्ञानविमुखाः ते दुःखिताः सन्ति। कः दुःखितः भवति? यस्य ज्ञानं न भवति। तर्हि सर्वेषां ज्ञानार्थम् एकः अन्यः कश्चित् वेदः कल्पनीयः वर्तते। तदानीं स वदति, देवाः वदन्ति, क्रीडनीयकमिच्छामो दृश्यं श्रव्यं च यद् भवेत्। क्रीडनीयकम् इति कथनस्य तात्पर्यम् आनन्दप्रदं भवेत्, अथ च दृश्यं श्रव्यम् उभयमपि भवेत्। तर्हि इदानीं यः कार्यक्रमः प्रचाल्यते अत्र तत्र सर्वत्र प्रायः अहं पश्यामि, तत्र आनन्दप्रदमपि वर्तते, दृश्यमपि वर्तते, श्रव्यमपि वर्तते। कोरोना काले अस्मिन् सर्वे छात्राः अनेनैव माध्यमेन पाठिताः भवन्ति, अस्माकम् आचार्याः पाठयन्ति अपि। तत्र भवताम् एतत् सत्रं निश्चितरूपेण अत्यन्तम् उपयोगी वर्तते। अस्माकं तावत् ये अध्यापकाः सन्ति तेषां ज्ञानवर्धकं वर्तते। यथा अस्माकं शास्त्री महोदयैः उक्तं, ते बहुधा नवं किमपि चिन्तयन्ति, तेषां चिन्तने सर्वथा नवा काचित् दृष्टिः भवति। संस्कृतस्य प्रचारः कथं न केवलं भारते, सम्पूर्णे विश्वे भवतु एवं तावत् ते निरन्तरं चिन्तयन्ति। तर्हि तैः यत् पक्षत्रयम् उपस्थापितं, प्रथमं संस्कृतज्ञानं भवतु, संस्कृतज्ञानं भाषाज्ञानमपि भवतु, भाषायां निबद्धं यद् वाङ्मयं वर्तते तस्यापि ज्ञानं भवति। न केवलं भाषाज्ञानेन सर्वं सिद्धं भवति, अतएव इदानीं तेपि कथयन्ति संस्कृतस्य सम्यक् ज्ञानं भवतु, तेन माध्यमेन शास्त्रज्ञानमपि करणीयं भवति। तर्हि संस्कृतज्ञानम् इति कथनेन भाषायाः ज्ञानमपि तन्निहितं तद् निक्षिप्तं ज्ञानम् उभयमपि तत्र ज्ञातं भवतु। द्वितीयं तन्त्रज्ञानं, यतोहि तन्त्रयुगः वर्तते, यदि तन्त्रं सम्यक् न जानाति दूरं यावत् गन्तुं न पारयति। इदानीं स समयः गतः, करोना काले एतत् सर्वथा अस्माभिः दृष्टमपि, कक्षा सर्वथा तिरस्कृता निष्कृता। इदानीं कक्षाध्ययनं कुत्रापि न भवति, अध्यापनं कर्तुं न शक्यते तन्त्रमाध्यमेनैव। तर्हि तन्त्रज्ञानं भवति, संस्कृतज्ञानं भवति, अथ च उपस्थापनपद्धतिः। यदि उपस्थापनपद्धतेः ज्ञानं नास्ति तदपि सर्वथा सर्वं निरस्तं भवति। तत्र कथम् उपस्थापनपद्धतिः भवेत् तस्य प्रशिक्षणं, तन्त्रज्ञानस्य च प्रशिक्षणम् इदानीं भवद्भिः क्रियते। अस्माकं किं तत्र अस्माकं सौभाग्यम् एवम् अस्ति, लाल बहादुर शास्त्री संस्कृत विद्यापीठेन EPG पाठशालायां प्रायः 17-2000 वर्षतमे एका योजना लब्धा मानव संसाधन विकास मंत्रालयस्य UGC द्वारा। तत्र प्रायः 600 यावत् पाठ्यक्रमाः आयोजिताः। सम्यक् रूपेण प्रायः 80 विद्वांसः तत्र भागं गृहीतवन्तः। विविधेषु विषयेषु 16 पत्राणि तत्र निर्मितानि। तस्य तावत् प्रचारः जातः स्वयं पोर्टल द्वारा। ते सर्वेपि अत्यन्तं तावत् प्रशंसिताः जाताः, सर्वेपि पाठ्यक्रमाः। ततः प्रभृति अस्माकमपि काचित् रुचिः जाता। विगतेषु वर्षेषु विद्यापीठेनापि अस्माकं छात्र, यतोहि अस्माकं पार्श्वे पंडित मदन मोहन मालवीय राष्ट्रीय शिक्षक प्रशिक्षण मिशन यद् वर्तते भारत सर्वकारस्य, तन्माध्यमेन एकं अध्ययन केन्द्रं स्थापितं वर्तते विद्यापीठं, यस्य मुख्यम् उद्देश्यं भवति अध्यापकानां प्रशिक्षणं। तत्र भाषा प्रशिक्षणमपि क्रियते, प्रविधि प्रशिक्षणमपि क्रियते, तंत्र प्रशिक्षणमपि क्रियते, एतत् उभयमपि क्रियते। तर्हि 17तमे वर्षे एकं प्रशिक्षणं ICT द्वारा अस्माभिः विहितं,
पुनः 18 वर्षे एकं प्रशिक्षणं कृतम्। एतत् सर्वं परीक्षणं कक्षायां जातम्। पुनः 19तमेपि एकं मोबाइल बेस्ड टीचिंग एंड लर्निंग एतदपि कृतम्। अनन्तरं पुनः 20 वर्षतमे प्रथमं तावत् कक्षामाध्यमेन एकं कृतं डिज़ैन् डेवलपमेंट एंड डेलिवर ऑनलाइन कोर्सेस थ्रू स्वयं पोर्टल इति। तत्रापि प्रशिक्षणम् अस्माकं प्रायः 40 अध्यापकानां जातं। ते बहिस्थाः आसन्, न तावत् विद्यापीठे, केचन विद्यापीठीयाः अपि आसन्। अनन्तरं पुनः तत्रैव 20-20तमे वर्षे अस्माकं मार्च मासेपि मार्च मासस्य 2 दिनाङ्कात् 4 दिनाङ्कं यावत् ऑनलाइन असेसमेंट टूल्स एंड प्रोसीजर इत्यस्मिन् विषयेपि प्रशिक्षणम् अस्माभिः कृतम् अस्माकं विद्यापीठेन। तत्रापि प्रायः 30 प्रतिभागिनः भागं गृहीतवन्तः। अस्माकम् अस्मिन् मई मासे ऑनलाइन मेथड द्वारा अस्माभिः डिज़ैन् एंड डेवलपमेंट टेक्स्ट एंड इमेज ई रिसोर्सेस इत्यस्मिन् विषये एकं प्रशिक्षणम् ऑनलाइन माध्यमेन जातम्। अत्यन्तं सफलं जातं। तत्र 13 दिनाङ्कादारभ्य 15 दिनाङ्कपर्यन्तं जातं। तत्र प्रायः 250 जनाः भागं गृहीतवन्तः। अनन्तरम् इदानीं सद्यः एव डिज़ैन् एंड डेवलपमेंट ऑडियो एंड वीडियो ई रिसोर्सेस् मई मासस्य 26 दिनाङ्कादारभ्य 28 दिनाङ्कं यावत् तत्र एकं प्रशिक्षणम्, एका कार्यशाला विहिता। तत्रापि 250 जनाः भागं गृहीतवन्तः। यद्यपि आवेदनानि बहूनाम् आसन्, यथा शास्त्री महोदय उक्तम्, अस्माकं किं दौर्भाग्यम्, अस्माकं प्रवृत्तिः किं भवति, इदानीं छात्राः अधिकाः भवन्तु, तेषां गुणाः कीदृशाः सन्ति तस्मिन् विषये विचारः न भवति। अतएव सर्वेषां तावत् छात्राणाम् अधिका संख्या भविष्यति, कदाचित् अस्माकम् अधिकं तावत् यशः भविष्यति इति विचारी जनाः एवं कुर्वन्ति। किन्तु एतेषु पाठ्यक्रमेषु अस्माकं पदानि तावत् आरक्षितानि भवन्ति। ते आवेदनं ये कुर्वन्ति तेषु योग्याः ये सन्ति, येषां कृते एतद् अवश्यं वर्तते इति विचार्य तावत् निर्धार्य तेषां कृते एव अनुमतिः दीयते। इदानीम् अस्मिन् मासेपि पुनः तावत् जून मासेपि एका कार्यशाला डिज़ैन् एंड डेवलपमेंट ऑनलाइन असेसमेंट इति 8 दिनाङ्कादारभ्य 10 दिनाङ्कम् अस्ति, निर्धारितम् अस्ति जून मासे। पुनः 18 दिनाङ्कात् आरभ्य 20 दिनाङ्कं यावत् जून मासस्य इति द्वितीया कार्यशाला अस्ति आयोजिता, क्रिएटिंग एंड मैनेजिंग ऑनलाइन क्लासेस इति। तर्हि वस्तुतः अयमेव मार्गः इदानीं वर्तते शास्त्राणाम् अध्यापनस्य। यदि अस्माकं छात्राः अस्मिन् विषये पारङ्गताः न भविष्यन्ति, अस्माकम् अध्यापकाः यदि पारङ्गताः न भविष्यन्ति, निश्चित रूपेण यद् अस्माकं लक्ष्यं वर्तते संस्कृतस्य प्रचारः, संस्कृतज्ञानं, भारतीया या संस्कृतिः वर्तते इदानीं सम्पूर्णे देशे स्वयमेव प्रतिष्ठिता भवति। पूर्वं तावत् अस्माभिः बहुधा प्रयत्नः कृतः, अस्माकम् आचार्यैः यः प्रयत्नः कृतः तेन तु कदाचित् अस्य देशस्य विश्वगुरुत्वम् आसीत्। एतद्देश प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवः। इदानीं तच्चरित्रं स्वयमेव इदानीं प्रसिद्धं जातं। किन्तु संस्कृते यन् निहितं वैशिष्ट्यं वर्तते, यत् ज्ञानं वर्तते, लोकोपयोगी यत् वर्तते, येन खलु ज्ञानेन सर्वेषां मानवानां कल्याणं भवितुमर्हति, तद् ज्ञानं शास्त्रेषु निहितं वर्तते। अस्माकं प्राचीना परंपरा मौखिकी परंपरा आसीत् जानन्ति भवन्तः। अनन्तरं तावत् लेखनपरम्परा आगता, हस्तलिखिताः ग्रन्थाः, इदानीं बहवः हस्तलिखिताः ग्रन्थाः अप्रकाशिताः सन्ति। अनेन तन्त्रज्ञानेन तस्य तेषां ग्रन्थानां प्रकाशने सौविध्यम् आगमिष्यति, तेषां पठनेपि यथा लिप्यन्तरणेपि कौशलं भविष्यति। तत्र अप्रकाशिताः ते सर्वेपि हस्तलिखिताः ग्रन्थाः, मातृकाः ये तिष्ठन्ति पुस्तकालयेषु, तेषां प्रकाशनं भविष्यति। तत् निहितं ज्ञानं च सर्वत्र सुलभं भविष्यति। तर्हि एतद् यत् क्रियते प्रशिक्षणम् अत्यन्तम् उपयोगी वर्तते। अहं चिन्तयामि अस्माकं तावत् गिरीशनाथ झा महोदयानां यत् एवं विधाः कार्यक्रमाः सन्ति ते अवश्यमेव उपयोगिनः सन्ति। अहं तावत् अस्य तावत् कार्यक्रमस्य सफलम् आयोजनाय बहुशः वर्धयाम्यामि तान्। अथ च ये प्रतिभागिनः सन्ति तेभ्यः अपि अस्माकं शुभकामनाः वर्तन्ते। भवतां जीवनं सफलं भवतु, उज्ज्वलं भवतु। भवतां लक्ष्यं यद् वर्तते संस्कृतस्य प्रचारस्य, संस्कृते निहितं यद् ज्ञानं तस्य प्रचारस्य, तत् सफलं भवतु इति उक्त्वा अहं स्वकीयां वाचम् अत्रैव अवसायामि। तेषां कृतेपि कार्तज्ञं विभर्मि
जैहि खल अयम् अवसरः लब्धः शास्त्री महोदयानां दर्शनं विलम्बेन जातं यतो हि कोरोना माध्यमेन ते न गच्छन्ति इतस्ततः कदाचित् दूरवाण्या वार्ता भवति। वर्खेडी महोदयानां स्वयमेव तावत् गिरीश झा महोदयानामपि दर्शनम् अद्य तावत् भवति अनेन तन्त्रेण। तर्हि एतत् तन्त्रं सर्वथा उपकारी वर्तते। बहु कार्यं करणीयम् अस्ति, शनैः शनैः सर्वम् अस्माभिः क्रियते, करिष्यति च इत्युक्त्वा अहं स्वकीयां वाचम् अत्रैव अवसायामि। नमस्करोमि, धन्यवादाः। बहुत बहुत धन्यवाद रमेश चंद्र जी, आपने अपने वक्तव्य में बहुत संक्षेप में सारी बातों को रखा और जो इस विषय की महत्ता है और जिस विषय में कार्य हो रहे हैं जेएनयू में और अपने विश्वविद्यालय में आपने उनकी रूपरेखा प्रस्तुत की और हमने कई अवसरों के साथ में भी कार्य किया है और हम उम्मीद करते हैं कि हम आगे मिलकर कार्य करेंगे। और विद्यापीठ एक नई विश्वविद्यालय है और बिल्कुल हमारे पड़ोस में है और जेएनयू विद्यापीठ में मैं समझता हूँ कि कोलैबोरेशन की असीम संभावनाएं हैं और हमारे छात्र, हमारे शिक्षकगण आपस में मिलकर कार्य करें तो ये बहुत ही आगे इसको हम ले जा सकते हैं। तो आपका बहुत बहुत धन्यवाद और आपका स्नेह और आशीर्वाद हमें मिलता रहे भविष्य में भी, इसी कामना हम करते हैं। बहुत बहुत धन्यवाद।